పక్కన పెట్టి తీసుకొని వెళ్ళారు ఆవిడ. అందుకే పక్కన పెట్టి అంటే మగవాళ్ళు బయట కూర్చుంటున్నారు. ఏం చేద్దాం అయితే ఏం జరగమ్మా పిలిచావు? हरे यस्य जप्रेदो भवद्वाह जोधा जाजमन्वहं प्रियभञ्जन्ध श्रीकामस्यन्त वेदानन्दगर्मे जगले देदुश्रुताः श्रीन्देवता पद्मानडे पद्मरो पद्माक्षे पद्महं वत्सर्यन्नलभ नाशभामदेहे भवन्ते कृतपुण्यानां भक्तानां श्रीसोक्तुञ्जवेत् सदा एवम् अयं मुहूर्त शुभमुहूर्त हस्तमुहूर्तकाले सूर्यादीनां ग्रहाणामत्यन्तानुकूलताबलसिद्धिरस्तो आजम्या केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः त्रिनेत्राय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः द्युम्नाय नमः अनुद्धाय नमः पुरुषोत्तमनारदधर्माच्युताय जनार्दन उपेन्द्रारेः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः प्रतिष्ठन्तो भद्रप्रसाजाः यदे भंभर्गाः यदेषामनुदेन ब्रह्मकर्म समार्पयम्बोः गुंजबाहवं जनहन्तबाह गुंजोगुं दुःसोद्रवरेहन्यमर्गो देवस्य धीमहि धियो यो नः प्रचोदयाः दोमाबोध्योधरितमतं ब्रह्मा भोर्भवस्वरम् अंदर కూడా మమానుకోండి యజమానస్యాః ఉపాదదక్షయ ద్వారా పరమేశ్వరం జిష్యా పరమేశ్వర ప్రీత్యర్థం శుభాభ్యాం శుభ స్వామినమృతోద్రి మహావిష్ణురాగ్నియ ప్రవర్తమానస్యాద్య బ్రహ్మణాజిరాబ్ధే శ్వేతవరాహ కల్పే వైవశ్వతన్వంతరే కలిగే ప్రథంబాదే జంబోద్వీపవర్తవర్షే భరతఖण्डमेरो दक्षिणभागे श्रीशैलशीशान्यप्रदेशे कृष्णा गोदा परिवर्मजेशे भगवतालये भगवतसन्निधोऽस्मिन् व्यवहारिक वर्तमानजान्तरमानः क्रोधि नाम संवत्सरे उत्तरायणे ग्रीष्मऋतोः आषाढमासे शुक्लपक्षे पञ्चम्योपरि षष्ट्यां वासरः वासरस्थो बृहस्पतिवासरे शुभवासरे शुभनक्षत्रे शुभैगे शुभकर्मणे एवं तदङ्गध्यानं ॐ प्रणवार्धाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय श्रीदक्षिणामूर्तये नमो नमः तदङ्गकलशाराधनं करते कलशङ्गन्धविगन्धमिडियं सङ्गकलशाराधनं करते कलशङ्गन्धविष्पाक्षतानिव्या हस्तेनासाद्या कलशस्य मुखे विष्णुकण्ठे रुद्रसमाश्रिताः मूलत ब्रह्म मध्ये मातृगण सागराक्षो सागरा सर्वे सप्तद्वीपा सुन्दरारकवेद सामवेदो दृढाङ्गशैकनिकलशाम्बो समाश्रिताः आकलशेः सुधा बहुत्रे यज्ञशिवचिदेवृडाभो ज्योतिषाभो सुविशाभो सर्वा देवताभो भोर्भवसुराभो गङ्गे जमने कृष्णैवतावरे सरस्वती नर्मदे सिन्धुकावरजलेश्वनि सन्नङ्गर्वायान्दगुरुदक्षैद्वारकाः कलशोदकेन पूजा द्रव्याणि सम्प्रोक्ष्याः देवं सम्प्रोक्ष्याः आत्मानं च सम्प्रोक्ष्याः आवाह्याः అవాహయాహవం ఇదే మధ్యలో వస్తుందని అన్న మొత్తం రాయమన్నా నేను కాశ్మీర్ గోతదుర్గా పవన్ కుమారవతి ప్రియాంకనది హరిత్వికనమ్యా ఆయుష్యాభివర్ధంగా కలశాం దేవం ఆత్మానం సంప్రోక్ష్య తదంగాధ్యానం సద్యో జాతాయ చావాహయామి ఆవాహనం సమర్పయామి భవే భవేనాది పాదయో పాద్యం సమర్పయామి స్థయో అర్ఘ్యం సమర్పయామి ముఖే ఆచమన్యం సమర్పయామి ఉపచారికస్థానం భవిష్టాం యోగస్థానపూర్తే ధాతనాం హేరణాయేక్షసే योजस्वतमोत्सव भाजतेना हृदयमात्रः स्मारकमां वो यशक्षया यजन्वधापजनयधा जनाः शुद्धोदकस्थानम् ॐ नमः भगवते रुद्राय ॐ नमस्ते रुद्रामन्यवदोदैषवे नमः नमस्ते स्तुसन्मणे ॐ आव्याय दक्षेरं ॐ आव्याय स्वसमेतुते विश्वदस्वामरुष्यं भवावाजस्य सङ्गते दक्षीरेण स्थापयामि दक्षीरेण स्थापयामि पेरुगुन्दा तदिग्रामन्नोरगाशं विष्णोरस्य भाजनः श्रोभिनोमुखाकुन्दनास्थापयामि रत्नास्थापयामि दधिग्रामनोरगाशं विष्णोरसभाजनः श्रोभिनोमुखाकुन्दनास्थापयामि शुक्रमासे यदि आर्जं शुक्रमासे ज्योतिरसि देवात्मनापचित्रेण भवित्रेण वसो सूर्यस्य रश्मिभिः नियुन्दा शुक्रमासे ज्योतिरसि देवात्मनापचित्रेण भवित्रेण वसो सूर्यस्य रश्मिभिः आर्जं स्थापयामि मधुवादारदायिते मधुक्षन्धिन्दवः माध्वेः न सन्तोषदेः मधुनक्तमदोषदेः मधुवत्मार्थिमगोमरजामधुस्तन्नापिता मधुमान्न वनस्पति मधुभागवस्य सूर्याः माध्वेर्घावो भवन्तनः इति मधुना स्थापयामि साधु भवेन्द्राय सायुन्द्राय भवेद्राम्णेः सायुर्भद्राय भवेदः इति शक्रेण स्थापयामि इति शक्रेण स्थापयामि शक्रेण स्थापयामि यात्फलानीर्या इति फलं यात्फलानीर्याः फलापुष्पायास्य पुष्पणेः बृहस्पतिवसोदा स्थानमुञ्चन्तकं वसः इदं फलोदकेन स्थापयामि याफलानीर्याः इति फलं याफलानीर्याः फलापुष्पायास्य पुष्पणेः बृहस्पतिवसोदा स्थानमुञ्चन्तकं वसः पयिण्डति ॐ योपां पुष्पं वेदा पुष्पवान् प्रजावान् पशुवान् भवति इति पुष्पोदकेन स्थापयामि
ओम यो बाहं पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवते पुष्पोदकेन स्तभयावे इति पुष्पोदकेन स्तभयामि ओम् अवैष्णव्य विवाह स्थानभुर्जधातनाम हिरणायक्षते योजस्य पदमर्ष भाजयतेन हस्तेरमात्राः स्मारकमं वः शिक्षया योजनवधा भोजनयदा जनाः यजमान् गोपनीलगोत्रभस्याः शिववरप्रसादनामधेयाः वेङ्कटगायत्री नमधेयस्मितानमधेयाः स्वाद्रक्षानाम्याः ईश्वराजमुखे राजद्वारे सर्वदा यजमान् नागेन्द्रगोत्र सुरेशबाबुनामधेय उमादेवीनामधेयः विश्वतेजानामधेयः रेणु श्रीराम्याः ईश्वराजमुखे राजद्वारे सर्वदा दिग्विजय यजमानस्याः नागरगोत्रभस्याः यजमान यजमानस्याः बैडबलगोत्रभस्याः दिनेश कुमार नामधेयः ईश्वर राजमुखे राजद्वारे सर्वदा दिग्विजय प्राप्त महदेश्वर्या नमभेष्टवधे यजमान बैडबलगोत्र सतीश कुमार नामधेयः दिनेश कुमार नामधेयः ईश्वर राजमुखे राजद्वारे सर्वदा दिग्विजय प्राप्त महदेश्वर्याभिवर्जितम् ओं नमः भगवते भवं नमो नमस्ते रुद्रमन्यव उदो देशभैरवस्य बाहुभ्यां ते नमः यादिश्वतमाशवं भगवते नोहद्वाद्रव्याय तमदयानोर्द्रुमडयायतेर्दृशिवादनोरभरवगजनिदानशिवाः चिन्तमयागिन्दाब्जाक्षेः आमिषगन्धस्तेः विभजस्तवेजवाङ्गीर्दृतां पुरमाहिकं देह बृह्ण्यगतोषवेन विधात्वागरिधाज्यवधामदेधानद्रवेक्ष्वकं समना सदोद्य भोजदेवज्ञाः प्रथमोधैव्यपजुवैः सुर्वाण्यम्बेन्द्रवाहस्य यातधान्यः जोयस्थाम्रोरणमतुभवृषमङ्गलाः ये वागोर्द्राभिजौदिक्षदाधास्तुभविषगुमिडेमेः असव्यापसर्पतनीलग्रीवाविलोहितः वृदैरङ्गपात्रषण्णतृण्डार्यः वृदयं स्वाभवदान्यहिष्ठ प्रलयादिनः नभोस्तनेलग्रवायसहस्राक्षायिमृधेः धोयः सहद्वानन्देभ्यः करणमः प्रमुञ्चतनभ्यो रात्रिवजाम्यासदयस्य भरता भगवामदजयश्वकं सहस्राक्षनिशेर्या शर्यानामकाशमनुस्मनाभिभावचन्दनकवर्तनाभिषल्यबाणवाकुदानेधनस्यजवा आभुरशङ्गदेहे यातः द्रवडुष्टमस्ते बहुतेदनो होगास्मान् विश्वस्मैक्ष्मया प्रभुजः नमस्ते स्वायुधायनादाष्टवेः एव भाभ्यां तेन बबाहुभ्यान्दवधन्मनैवर्ते धन्मनो यदृस्मान् वर्णन्त्य विश्वदाः द्वयस्तवरेश्मृदः नमस्ते स्तुभगनुसहस्राय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिगाग्निकालहे कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय ध्रुवेश्वराय साजवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवाय शनान्यजाञ्जपदे नमो नमोक्षेभ्यः हरिकेशेभ्यः पशूनां मदे नमो नमः तस्मिञ्जरायुषेमदेवतीनां मदये नमो नमः भगवाय शङ्करस्थैरानां मदये नमो नमः शङ्करसमुदयस्कराणां मदये नमो नमः मुञ्चिते प्रविञ्जय स्थायुनां मदये नमो नमः निजर्भे भद्रायारण्यानां मदये नमो नमः सृगाभ्यो जगाकुं धंष्टदां मदये नमो नमः शमग्धः नग्दञ्जरप्रकुन्तानां मदये नमो नमः स्टेज्वाकृतराय कुलुञ्चानां मदये नमो नमः शुभध्यो धन्वार्दिशुभो नमो नमः धन्वानेभ्यः प्रतिधानेभ्यः शुभो नमो नमः यजद्भवज्रेद्भ्यो शुभो नमो नमः आसीनेभ्यः शयानेभ्यः शुभो नमः इष्टभ्यः जागृतशुभो नमो नमः शिष्टभ्यः तावद्भ्यः शुभो नमो नमः स्वाभ्यः स्वाभदेभ्यः शुभो नमो नमः स्वाभ्यः स्वदेभ्यः शुभो नमो नमः नमाभ्यादिनेभ्यः विविध्यन्तेभ्यः शुभो नमो नमः गुणाभ्यः श्रीकुमारेभ्यः शुभो नमो नमः कुक्षाभ्यः कृष्णपतिभ्यः शुभो नमो नमः राजेभ्यः राधपतिभ्यः शुभो नमो नमः गणेभ्यः गणपतिभ्यः शुभो नमो नमः विरूपेभ्यः विश्वरूपेभ्यः शुभो नमो नमः महद्भ्यः शल्लकेभ्यः शुभो नमो नमः हृदयेभ्यः हृदयेभ्यः शुभो नमः हृदयेभ्यः हार्दपतिभ्यः शुभो नमः सेनाभ्यः सेनानिभ्यः शुभो नमः शूद्रेभ्यः सङ्ग्रहेभ्यः शुभो नमः हस्तक्षभ्यः रकारेभ्यः शुभो नमः कुलालेभ्यः कर्मारेभ्यः शुभो नमो नमः ज्येष्ठेभ्यः निषादेभ्यः शुभो नमो नमः ईश्वरेभ्यः धन्वगुरुभ्यः शुभो नमो नमः मृगभ्यः शनेभ्यः शुभो नमो नमः अश्वभ्यः अश्वपतेभ्यः शुभो नमो नमः नमाभ्यादिनेभ्यः विविध्यन्तेभ्यः शुभो नमः मृगणाभ्यः श्रीकुमारेभ्यः शुभो नमो नमः कुक्षाभ्यः वृषपतिभ्यः शुभो नमो नमः राधेभ्यः व्रातपतिभ्यः शुभो नमो नमः गणेभ्यः गणपतिभ्यः शुभो नमो नमः विरूपेभ्यः ईश्वरोपेभ्यः शुभो नमो नमः महद्भ्यः शल्लकेभ्यः शुभो नमो नमः हृदयेभ्यः हृदयेभ्यः शुभो नमो नमः हृदयेभ्यः रथपतिभ्यः शुभो नमो नमः सेनाभ्यः सेनानिभ्यः शुभो नमो नमः शूद्रेभ्यः सङ्ग्रहेभ्यः शुभो नमो नमः हस्तक्षभ्यः रकारेभ्यः शुभो नमः कुलालेभ्यः कर्मारेभ्यः शुभो नमः ज्येष्ठेभ्यः निषादेभ्यः शुभो नमो नमः ईश्वरेभ्यः धन्वगुरुभ्यः शुभो नमो नमः मृगेभ्यः शनेभ्यः शुभो नमो नमः स्वभ्यः स्वपतिभ्यः शुभो नमो नमः नमः भवाय रुद्राय नमः सर्वाय वज्रपदये नमः नीलग्रीवाय दिगन्ताय सहस्राक्षाय जन्ने नमः गिरिशाय ज्येष्ठाय नमः वैष्णवाय यशपदये नमः हरस्वाय वामनाय नमः बृहदे वर्षे नमः वृद्धाय संवर्धने नमः क्रियाय प्रथमाय नमः द्वैजाय नमः शीघ्रियाय शीभ्याय नमः ऊर्म्याय धूर्म्याय धान्याय नमः वन्याय इक्षाय नमः श्रवाय तीसराय नमः हर्षजनाय नमः स्वराय गोविन्दाय नमः ब्रह्मणे वृद्धे नमः ब्रह्मणे गोविन्दे नमः दुन्धव्याय जनन्याय नमः दुष्टवेद ब्रह्मदाय नमः दुर्दाय वेदाय वायुधाय नमः नमः वत्याय नमः गाढ्यानीभ्याय सरस्याय नमः नाद्याय वसिन्दाय नमः गोव्याय नमः वट्याय नमः वट्याय वर्षाय नमः मेघ्याय यस्मै नमः वास्तव्याय वास्तवाय हर नमः सोमाय रुद्राय नमः स्थाम्राय रुणाय नमः सिंहाय वसुपदये नमः उग्राय भीमाय नमः अग्रवधाय रेवधाय नमः हन्द्राय
अनीयसे च नमः अक्षयभ्यो यशेभ्यो नमस्ताराय नमः च मय भवे च नमः शंकराय महेश्वराय नमः शिवाय होद्र नमस्तीजाय गुरुवार्याय वार्याय जाः प्रतनाय चोदनाय जा आधार्याय नमः आद्याय शिवाय जा हतगजे प्रबद्धाय गोष्ठ्याय स्थल्याय ज्येष्ठाय कपरेष्ठ नमः भागुंधर्याय नमः हर्याय नमः लोभ्याय लभ्याय वन्याय वनसेजाय नमः भगुरबाणाय च बिन्दधे नमः क्रियेभ्यो देवानागुमृतेभ्यो नमः क्षणिकेभ्यो नमः निरहतेभ्यो नमः विजन्मद्गेभ्यः द्रावेन्धस्पदे धरित्रनिर्लहिता येषाम्बुषाणा पाडे येषाम्बुषाणां येषाम्बसूनां अभेर्मरभञ्जाङ्गिनामतो यादेर्द्रशिवाद्रमशिवा विश्वाः भेषये शिवारुद्रस्य भेषयेनमृळि दिवसे मागोरुद्राय दिवसे कपटनेः क्षयद्विराय शमनमस्वैते सुरक्षाय नमः ब्रविधाद्रमदिविरास्तैः चदङ्गर्तसदं मुबाद्रो ग्रमराजुद्रस्थवानोन्यन्द्यश्वन्नपबन्धसेनाः प्रणद्रमद्रगायोः अवस्त्राः मगवादनस्तमेढ्वस्वगायतनिगायनुडयामिडुष्टवसुनाभः परमेक्षायुन्धारिकुतुमुद्राजरमणाकं वरदागहे विकर्तविलोहिताः लभस्तयस्तभगवः यास्ते सहस्रकमेते अन्यपबन्धदाः सहस्राणि सहस्रभः स्थवैहतयः दशामिशानभगवपुराजिनामुखाकुरे सहस्राणि सहस्रयर्द्राद्भूम्याहं देशागुं सहस्रयोजने धन्वानुधनसे यस्मिन्नमः जनवेहेन्द्रक्षे भ्राति नीलग्रीवास्तिकण्ठाः श्रवाधः क्षमाजराः नीलग्रीवा श्रीकण्ठा देवकुमरुद्राः उपसुधाः निरा नीलग्रीवा विलोहिताः हे भूतानामधिपतिगावसिकाशकवर्तना हे अन्येषोभिज्यन्ते पात्रे शुभदोजनानि विधां मद्रक्षन्ते लवृथा हे तीर्थानि प्रजन्ति सुकान्तसिंगणा हे तावन्तस्य भूयागुन्दसतीशोर्द्राविश्रे देशागुन्दश्रयोजने धन्वानुसे नमः रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे दिव्येषामन्नं पादवृस्थेभ्यो दश प्राचे दश दक्षिणा दश प्रतीजिशोर्द्वाः लभस्थेन मृडेन्द्रेन्निष्ठाः चिराद्वेष्टम्भो जम्भे दधामि त्र्यम्बकमुजामहे सुगन्धिमिष्टवर्धनमर्वारिकुन्दनानि चर्क्षे यमामृताः द्वयोर्द्राग्नाब्जोषेजा विश्वाभुवनानिवेशस्मै रुद्राय नमोऽस्तुः एते सहस्रमिदं भाषामृजोर्मर्जाय हन्तवेदान्निजस्यमायः द्रवान्नुजाभे विचवे स्वाहा चवे स्वाहा प्राणनङ्ग्रन्थिरशिरुद्रमशान्तकः तेनान्यनाः व्याय स्वानमोर्द्राय विष्टवे वृक्षुर्मे बाहे सदाशिवम् सिंजमे मयस्मे प्रियंजमे कामस्मे कामस्मे सोमनस्मे भाद्रंजमे श्रेयस्मे हिस्मे भगस्मे द्रवणंजमे इंदाजमे दद्दाजमे क्षेमस्मे दुर्जमे महस्मे सौम्यस्मे झात्रंजमे वसुस्मे शेरंजमे लहिंजमे अक्षंजमे दीर्घायत्रंजमे नवत्रंजमे भयंजमे सैनंजमे शोषाजमे सुनंजमे ओम शान्निशान्निशान्निः संभोध पृथिव्यैरथाः ज्या विश्वकर्मण समर्थदाति स्वदुष्टावे द्रौपमे देवपुरुषस्य समाचारमग्रे वेदाः नयतं पुरुषं महान्तम् आदित्यवन्नं नमस्तपारे द्रवाणि रूपाणि भिज्यतिरः नामानि कृत्वा व्योतनेधास्तेः भं धातावृस्ताद्यमदाजहारः चक्रप्रविद्वान् प्रदेहसहस्राः तमेवं विद्वान् मृतः भवतीनां मदमिच्छन्ति वेदः यो देवेभ्यातपति यो देवानां पुरोहिताः पूर्वो यो देवेभ्यो जातः नमर्जाय ब्राह्मयर्जं ब्राह्मं जनयन्तः देवाग्रेत ब्रवन्नस्वैवं ब्राह्मणो विजातस्य देवा अशन्वदेरेष्यते लक्ष्मीश्च पत्न्योः रात्रे पार्श्वे नक्षत्राणि रूपं शुनोयार्तं मनुष्याणां मनुष्याणां सर्वं मनुष्याणां शयोरावृणे महे गातुं विज्ञाय गातुं विज्ञमते देवी स्वस्त्रस्तुनाः स्वस्त्रमाणसेव्याः वोर्धञ्च गातभेषन्नोस्तुतिपदेः संयजुष्पदे ॐ शान्तिशान्तिशान्तिः गन्धद्वारान्द्रादृशां निचुष्टाङ्गर्षणीः ईश्वरेकं द्रवभूतानन्दाभ्यो वे श्रीमनुसकाममागोतिं वाच सज्जमसे महे विजुनागो रोपमनस्य श्रीताम्यजः कतमेन प्रजापतामे शम्भवगतमाश्रियं वाचः मे कुलयार्द्रां व्यकरणीमिष्टपिङ्गलां हिवालिन्द्रां हिरण्मयीं लक्ष्मीं जातवेद तेषां श्रियं लोके देविष्ठानधराधामद्रीं दृढमहं प्रपञ्चे लक्ष्मीर्नशदां वृणे आदित्यवन्नतपथो जातः वनस्पतपक्षादविल्वः तस्य बालान्दवधानबायान्द्रायास्य बाह्याः लक्ष्मी उपैतमां देवतः कीर्तिशमणिनाथः अदिवण्डि कल्पितः कीर्तिशमणिनाथः प्रातर्भूतोऽसुराष्टेऽस्मिन् कीर्तिमृत्युन्धः ज्येष्ठां लक्ष्मीर्नाजाम्यहम् अभूतिमसमृत्युञ्च सर्वान्निन्नतमे गृहादिगन्धद्वारान्द्रादृशां चिपुष्टाङ्गर्षणीः ईश्वरीं सर्वभूतानहन्ताभ्यो वे श्रीमनसकाममाकुतिं वाच सत्यमसेमहे विशोनागुरवमनस्याः श्रीतां यशः गतमेन प्रजापतामे शम्भवगतमाश्रियं वाचमे कुलयार्द्रां व्यकरणीमिष्टपिङ्गलां विहवालीन्द्रां हिरण्मयीं लक्ष्मीं जातवेद ममावह तामावह जातवेद लक्ष्मीर्वणगामरेहिं स्याम् हिरण्यमिन्देयं गावोधास्योन्मिन्देयं पुरुषाणं महादेव्या च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ यस्तेः मन्यदृशाय धावयोपशमानयोगदाह्यामदासमार्यन्द्वयाः यथस्फूर्तेन सहदासहस्वता मनुरिन्द्रः मनुरेवासदेव मनुर्होता वृणो जातवेः दाः मन्युमिषेळते मानहिर्याः वाहिनोः मन्यो
तपसा सजोषाभिः मन्योतभिस्थभिः यान्दवसा विजाभिजः चतुर्णो मित्राः रुद्राः दस्याः च विश्वावशोन्याभरात् वर्णः मन्योभ्यो द्योजा स्वयमुर्भमोः विमादयः स्वजर्षणदहर्षाः वानस्माः स्वजः प्रतनासुरेः वागसन्नपव्रेः दोष्पदभगर्वाः अभिषस्य प्रचेतान्त्वाः मन्योगजहेलाहुं स्वादनर्वलयाः यमेन्द्रे स्वमे निर्वाङ्प्रतिजनसहरेप्सुदाय्यः मन्योः वज्रणविभाभो स्वनाः रदस्योन् तदवध्यापेः विप्रेः दक्षिणतोऽभामिताः वृत्राणिङ्गनाभोरेजोहमतेदरणन्मध्व अग्रमोभावोभां स्वप्रथमाभिभावाद्वयाः मन्योधरितमार्यन्तर्षमाणाः दृशिता मरुद्वाः दिग्मेशवायुधाः संशिषाः नाभयपर्यन्तनर अग्निरोभाः अग्निरव मन्यो द्विषितसहस्रसेनानेन सहरे हृदयेति यद्वायुद्रण्वसोजमाः नो विमृतोः नस्वाधाश्चमन्यो अभिमाः दिवस्वैर्जन्मृणन् ब्रमृणन् ब्रह शत्रुणो उग्रन्ते बाजोः वार्द्रेव शिवशन् नैष एकजद्वम् एकः भवनामशवन्यविडत विषं योधये शंसशादिर्क्वयाः विजावह्यन्ति बन्धं घोषं विजायकर्णः जयशकुतेन्द्र इवानवब्रवः भोस्माकं मन्योदिभाववेः प्रियन्ते नाम सौरे गुरुणेयं शिवद्वाद संवेदा भवोद हवोः द्याधाजाविद्रिधागिधोः भवर्षपुत्रं गत्वाः न मन्यो सह मे दिशो न अवोः विश्वत परिबान्धु सर्वदस्यान् ईशान्देराजा विद्महे तापसपुत्राय धीमहि तन्नो मन्यप्रचोदयात् पृथ्वी शान्ता शाग्ना शान्ता शमे शान्ता शकुं शमयतो अन्तरिक्षकुं शान्तं तद्वायुना शान्ता शकुं शमयतो शान्ता सादित्येन शान्ता शमे शान्ता शकुं शमयतो पृथ्वी शान्ति अन्तरिक्षकुं शान्ति नक्षत्राणि शान्तिरापश्यान्ति पोषये शान्ति वनस्पतयः शान्ति ब्रह्म शान्ति ब्राह्मणः शान्ति शान्तिं करोमि शान्तिर्मेऽस्तु शान्तिः देशदेशतपो मेधाः जैन्यदुष्पदे शान्तिं करोमि शान्तिर्मेऽस्तु शान्तिः नमः ब्रह्मणे नमः स्वग्नये नमः पृथिव्यै नमः सुदेव्याः नमः वाचे नमः वाचस्पतये नमः विष्णवे बृहते करोमि ॐ शान्ति शान्ति शान्तिः सहना भवतु सहना भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु ॐ शान्ति शान्ति शान्तिः हिरण्याभिषेकोऽस्तु सुवर्णाभिषेकोऽस्तु साम्राज्यपट्टाभिषेकोऽस्तु हर नमः पार्वतीपतये हर हर महादेव సరిపోతుంది वरणार्थे क्षुतान्धर्व्यामे बलवकरणाय नमः विश्वे पूजयामि भवाय देवाय नमः सर्वाय देवाय नमः पशुपतेर्देवाय नमः उग्राय देवाय नमः भीमाय देवाय नमः महतो देवाय नमः लोपलिच्यते भवस्य देवशपते नमः सर्वस्य देवशपते नमः ईशानस्य देवशपते नमः पशुपतेर्देवशपते नमः उग्रस्य देवशपते नमः भीमस्य देवशपते नमः हतो देवशपते नमः
धनपतये नमः रुद्रपदान्तिकाय नमः वर्धाय नमः वर्धलिंगाय नमः हिरण्याय नमः हिरण्यलिंगाय नमः सुवर्णाय नमः सुवर्णलिंगाय नमः भवाय नमः भवलिंगाय नमः सर्वाय नमः सर्वलिंगाय नमः आत्माय नमः आत्मलिंगाय नमः परमाय नमः पर्वलिंगाय नमः यदुस्वामस्य दुर्जङ्गस्थापयति वाणिमन्त्रं भवेद्रं शम्भवे नमः विनाग्रे नमः जयजयग्राय नमः विरूपाक्षाय नमः गवर्धने नमः निर्लोहिताय नमः गड्वाङ्गे नमः जयजयग्राय नमः विरूपाक्षाय नमः कालकालाय नमः गर्भानदे नमः वज्रस्थाय नमः हरे नमः हन्तकाशुरन्नाय नमः गराक्षाय नमः कालकालाय नमः विष्णुधोडविग्रहाय नमः वज्रमोभय नमः ईश्वराय नमः स्कन्दाग्रय नमः हव्याय नमः पदाय नमः दक्षाय नमः दीक्षाय नमः गिरिगर्भस्य नमः इन्द्रश्रीवृताय नमः वाणीवृताय नमः सर्वसिद्धिप्रदायकाय नमः सर्वधर्माय नमः गर्भप्रियाय नमः सृष्टिकर्ते अनेकार्चिताय नमः शुद्धाय नमः बुद्धिवृते नमः शान्ताय नमः नन्दाय नमः ब्रह्मद्वेषविवर्जिताय नमः గంధం రాసి కన్నులు దిగండి नमः गोविन्दाय नमः सुब्रह्मण्यं गलाट అంటే కళ్ళు కనిపిస్తాయి दक्षाय नमः कलकालाय नमः गोविन्दय नमः शोभय नमः ईश्वराय नमः स्कन्दाग्रय नमः व्याय नमः बुधाय नमः दक्षाय नमः अध्यक्षाय नमः गिरिगर्भस्य नमः इन्द्रश्रीवृताय नमः वाणीवृताय नमः सर्वसिद्धिप्रदायकाय नमः सर्वधर्माय नमः सर्वदेवप्रियाय नमः सृष्टिकर्ते अनेकार्चिताय नमः शुद्धाय नमः बुद्धिवृते नमः शान्ताय नमः शान्ताय नमः ब्रह्मद्वेषविवर्जिताय नमः प्रसूतहितवेदनं श्रीकण्ठाय युहोदेश्वराय नमः स्थूलकण्ठाय नमः स्वयंकर्त्रे नमः सामघोषप्रिय नमः विष्णुवे नमः गिरिनेन्द्राय नमः भाग्येशाय नमः सर्वसिद्धिप्रदायकाय नमः सर्वधर्माय नमः सर्वदेवप्रिय नमः सृष्टिकर्ते नमः अनेकार्चिताय नमः शुद्धाय नमः बुद्धिवृते नमः शान्ताय नमः शान्ताय नमः ब्रह्म द्वेषविवर्जिताय नमः प्रसूतहितवेदनं नमः श्रीकण्ठाय नमः युहोदेश्वराय नमः स्थूलकण्ठाय नमः स्वयंकर्त्रे नमः सामघोषप्रिय नमः विष्णुनागन्धराय नमः अगेशाय नमः भवं शम्भवे नमः विनाग्ने नमः विजयग्राय नमः विरूपाक्षाय नमः कालकालाय कृपानिधये नमः विजयग्राय नमः विरूपाक्षाय नमः कालकालाय नमः विष्णुधोडविग्रहाय नमः भवं धनपतये नमः निधनपदान्तिकाय नमः वर्धाय नमः वर्धलिंगाय नमः हिरण्याय नमः हिरण्यसुवर्णाय नमः सुवर्णलिंगाय नमः भवाय नमः भवलिंगाय नमः सर्वाय नमः सर्वलिंगाय नमः आत्माय नमः आत्मलिंगाय नमः परमाय नमः परमलिंगाय नमः यदुस्वामस्य दुर्जङ्गस्थापयति वाणिमन्त्रं पवित्रं ओं नमो भगवते रुद्राय ऋषभाय नमः नारायणाय माधवाय नमः गोविन्दाय नमः ष्टवे नमः सूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः श्रीकेशाय नमः नाभाय नमः दामोदराय नमः उपेन्द्राय नमः हरे नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः नानाविधपरवलपुष्पाञ्जलिं समर्पयामि धूपम् धूपं वनस्पतिर्वैर्नानागन्धैः श्रमाग्रयः श्रवदेवानां धूपोऽयं मृतगृहीतां धूपमाग्रापयामि धूपं वनस्पतिर्वैर्नानागन्धैः श्रमाग्रयः सर्वदेवानां धूपोऽयं व्रतगृहीतां धूपमाग्रापयामि साक्षादेव नरश्यामदेवानन्दरुद्धाचवनं समर्पयामि धूपं वनस्पतिर्वैर्नानागन्धैः श्रमाग्रयः सर्वदेवानां धूपोऽयं प्रतिगृहीतां धूपमाग्रापयामि साक्षादेव नरश्यामदेवानन्दरुद्धाचवनं समर्पयामि नैवेद्यं महाचुष्कालवचनार्थ नारिकेलसहित कदलीफलयुताः क्षणकसहिताः मधुरपदार्थान् निवेदयामि ओं प्रणय स्वाहा भ्यो दघुरेभ्यो वरघोरद्रेभ्यः द्रवेभ्यो सर्वद्रवेभ्यो नमस्ते द्रदृढोभ्यः आनन्दगर्भरणिराजेन्द्रस्यां क्षान्धारयामि नमस्करामि हर हर नमः पार्वतीपतये हर हर महादेव सन्तत श्रीस्तो सन्मङ्गलानि भवन्तु नित्यश्रीस्तो नित्यमङ्गलानि भवन्तु आनन्दगर्भरणिराजेन्द्रस्यां क्षान्धारयामि नमस्करामि हर हर नमः पार्वतीपतये हर हर महादेव विश्वशम्भवं विश्वनारायणं देवमक्षरं परमं पदं विश्वतपरमान्नित्यं विश्वनारायणगुं हरिं विश्वमेवेदं बृहद्विश्वोपदेवदेवतं विश्वस्यात्मेश्वरगुं शाश्वतगुं सोमचितं नारायणं महाग्नेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणपुरः नारायणपरब्रह्म तत्त्वन्नारायणपुरः नारायणपरोऽध्यादाध्यानं षट्कारसुगन्धस्वगमरुद्रस्वं इष्टस्त्वं ब्रह्मत्वं प्रजापतेः तन्तदापापोज्योतिर्सोमतं ब्रह्म भोर्भवस्वरामधैतं विष्णवे चरुणनिरपतेज्ञा वै विष्णुः ज्ञैवान्दध प्रतिष्ठति स्तोत्रजहोतिष्ठवे स्वाहा ज्ञाय स्वाहा प्रतिष्ठा हि स्वाहेति नारायणाय विद्महे वासुदेवाय धीमहि
तन्नो विष्णुप्रचोदयात् ईशानसर्वविद्यानां ईश्वर सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवमेऽस्तु शिवम् ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ओम नमो भगवते दक्षिणामूर्ते मह्यं वेदां प्रज्ञां प्रयच्छन्तु स्वाहा दक्षिणामूर्ति देवताभ्यो नमः पादारविन्दयोः वेदोक्तसुमनदिव्या मन्त्रपुष्पाञ्जलिं समर्पयामि आत्मप्रदक्षिण नमस्कारान् समर्पयामि यानि काञ्चिपापानि जन्मान्तरकृतानि याः तानि तानि प्रेक्षन्ते प्रेक्षणपते पापोऽहं पापकर्माहं पापात्मा पापसम्भवाः त्राहि मां कृपया देवा शरणागतवत्सला अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष महेन्द्रान् संस्कारान् समर्पयामि पुनःपूजां जगर्षे चन्द्रमाच्छादयामि चाम्राभ्यां बीजां गीतं विश्रामयामि वाद्यं घोषयामि आन्दोलिकान् आरोहयामि अश्वान् आरोहयामि गजान् आरोहयामि अक्षन्तुలు ఉన్నాయా अक्षान् आरोहयामि सहस्राजोपचार शक्त्योपचार भक्त्योपचार पूजान् समर्पयामि हनयाध्यानावाहनादि षोडशोपचार पूजां च हनयाध्यानावाहनादि षोडशोपचार पूजां च आवसरणैवेजा च भगवान् सर्वात्मकः ఏదనం పరమేశ్వర సుబ్రహ్మణ్యేశ్వరుడు అంటే ఆయన స్వరూపమే కదా, ఈశ్వర స్వరూపమే. పైగా దక్షిణామూర్తి మేధా దక్షిణామూర్తికి ఎందుకయ్యా అర్చన చేస్తే ఏం ఫలితాలు కలుగుతాయంటే మేధస్సు పెరుగుతుందిట. చదువు కావాలంటే చాలా మేధస్సు పెరుగుతుంది, జ్ఞానం పెరుగుతుంది. జ్ఞానం పెరిగిన బట్టి దాన్ని బట్టి మిగతా అవన్నీ వస్తాయి. విచక్షణ జ్ఞానం కానీ గబక్కన మనం మంచి చేయాలా లేదా చెడు చేయాలన్నది కూడా దాని నుంచే కలుగుతాయి. అందుకనే దక్షిణామూర్తి ఈయనకి అధిపతి ఎవరు అంటే గురువు. ఉన్న నవగ్రహాల్లో గురువు చాలా విశేషం అన్నమాట. అందుకనే ఏకాదశ స్థానంలో కనుక గురుడు ఉంటే మిగతా గ్రహాలకి సపోర్ట్ చేస్తాట ఆయన. అందుకనే మన జాతకంలో ఎవరికైనా ఏకాదశంలో గురువు ఉంటే కనుక చాలా ఉపయోగం ఉంది. అంటే వాళ్ళ జాతకాన్ని బట్టి ఉంటుంది. ఆయన బాగా బలంగా ఉన్నాడంటే మిగతా గ్రహాలను సపోర్ట్ చేస్తాడు. ఇంట్లో ఇప్పుడు మన ఫ్యామిలీలో ఒకడు తక్కువ ఉంటే ఒకడు ఎక్కువ ఉంటే అరే నేనున్నాను, నీకున్న ధైర్యంగా నేనున్నానని డబ్బు పరంగా కావచ్చు లేకపోతే ఒక వాక్యంతో కానీ కావచ్చు, ఏదైనా సరే సహాయం అనమాట. అందుకనే ఈ గ్రహాల్లో గురుబలం బాగా ఉంటే ఏ పనైనా మనకి సాధ్యమవుతుంది అనమాట. అందుకని ఎవరైనా సరే ఈ యొక్క దక్షిణామూర్తి కనుక అభిషేకం అర్చన లేకపోతే శ్లోకాలు లేకపోతే విద్యార్థులు ఉన్నారనుకోండి దక్షిణామూర్తి శ్లోకాలు చదివితే మేధస్సు పెరుగుతుంది చక్కగా. దానివల్ల వాళ్ళకి జ్ఞానం పెరుగుతుంది అనమాట. అందుకని అందరూ కూడా చక్కగా ఈ దక్షిణామూర్తి అభిషేకానికి ఇంత ప్రాచుర్యం పొందిందని చాలా ఆనందంగా ఉంది మన క్షేత్రంలో. అందులో రావి చెట్టు కింద చాలా విశేషం కాబట్టి అందరూ కూడా చక్కగా ఈ దక్షిణామూర్తి యొక్క స్వామివారి అనుగ్రహాన్ని పొందవలసిందిగా ఆ పరమేశ్వరుడు ఆజ్ఞగా భావిస్తున్నాం. హరహర నమ పార్వతీపదే హరహర మహాదేవ. కృష్ణ పళ్ళెం ఆయురారోగ్యేశ్వరి సన్న ఎప్పుడు వచ్చా మొగల్రాజపురం శివాలయంలో విజయవాడ మొగల్రాజపురం శివాలయంలో గంగాభారతి సమేత శంభలింగేశ్వర స్వామివారి ఆలయంలో ఈ యొక్క దక్షిణామూర్తి కూడా ఉన్నారు. చాలా విశేషం. ఈ దక్షిణామూర్తికి ప్రతి గురువారం కూడా ఉదయం 9 గంటలకి అభిషేకం అర్చన ఉంటాయి. కూడా చాలామంది వస్తున్నారు, ఆ స్వామివారి అనుగ్రహాన్ని పొందుతున్నారు. అలాగే ఈ స్వామివారి కలగ అర్చన చేయడం గల విశేషం ఏంటి అంటే దక్షిణామూర్తి అంటే ఎవరో కాదు, పరమేశ్వరుడి స్వరూపంలోనే ఇదొక స్వరూపం దక్షిణామూర్తి. ఆయన ఎప్పుడు కూడా ధ్యానంలో ఉంటాడు, అంటే మేధా దక్షిణామూర్తి అంటారు. ఈయనకి అర్చనగా చేయడం వల్ల మేధస్సు పెరుగుతుంది, దానివల్ల చక్కగా జ్ఞానం పెరుగుతుంది. జ్ఞానం పెరగడం మూలాన చాలా అనేకమైన ఉపయోగాలు ఉంటాయి. చాలా బాగుంటుంది గురువారం నాడు కనుక ఈ అభిషేకం చేసినట్లయితే అని చెప్పడం జరుగుతోంది. ఓం నమః శివాయ. చేసావా?